ഇനി അടുത്തത് നമ്മൾ ദേവതർപ്പണത്തോട് ഇലയെ വെച്ചുവിട്ട് ഋഷിതർപ്പണത്തോട് എരുക്കലയും ദർഭേമാ ചേത്തിൻ്റെ വടക്കേ നുനിയാ വെച്ചിട്ട് നമ്മൾ നേരത്തെ ചൊന്നമാരി കൈക്കുള്ളാൽ 2 പ്രാവശ്യമാണ് തർപ്പണത്തെ പണ്ടത്. സർവദത്താത് ഗാർഗ്യാത് ഉപജായതഃ തസ്മൈ നമസ്തൃപ്തിരസ്തു തസ്മൈ നമസ്തൃപ്തിരസ്തു. സർവദത്തഃ ഗാർഗ്യഃ രുദ്രഭൂതേഃ ദ്രാഹ്യായണാത് ഉപജായതഃ തസ്മൈ നമസ്തൃപ്തിരസ്തു തസ്മൈ നമസ്തൃപ്തിരസ്തു. രുദ്രഭൂതിഃ ദ്രാഹ്യായണഃ ത്രാതാത് ഐഷുമദാത് ഉപജായതഃ തസ്മൈ നമസ്തൃപ്തിരസ്തു തസ്മൈ നമസ്തൃപ്തിരസ്തു. ത്രാതഃ ഐഷുമതഃ നികടാത് പാർണവൽക്കേഃ ഉപജായതഃ തസ്മൈ നമസ്തൃപ്തിരസ്തു തസ്മൈ നമസ്തൃപ്തിരസ്തു. നികടഃ പാർണവൽക്കിഃ ഗിരിശർമ്മണഃ കാണ്ഡവിദ്ധേഃ ഉപജായതഃ തസ്മൈ നമസ്തൃപ്തിരസ്തു തസ്മൈ നമസ്തൃപ്തിരസ്തു. गिरिशर्मा कांडे विद्धिः ब्रह्मवृद्धेः छंदोगमाहकेः उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. ब्रह्मवृद्धिः छंदोगमाहकिः मित्रवर्चसः स्थैर्यकायनात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. मित्रवर्चाः स्थैर्यकायनः सुप्रतीतात् औलुन्द्यात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. सुप्रतीतः औलुन्द्यः बृहस्पतिगुप्तात् शायस्थेः उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. बृहस्पतिगुप्तः शायस्थिः भवत्रातात् शायस्थेः उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. भवत्रातः शायस्थिः कुस्तुकात् शार्कराक्षात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. कुस्तुकः शार्कराक्षः श्रवणदत्तात् कौहलात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. श्रवणदत्तः कौहलः सुशारदात् शालङ्गायनात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. सुशारदः शालङ्गायनः ऊर्जयतः औपमन्यवात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. ऊर्जयन् औपमन्यवः भानुमतः औपमन्यवात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. भानुमान् औपमन्यवः आनन्दजात् चान्दनायनात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु. आनन्दजः चान्दनायनः
शाम्बाद् शार्कराक्षाद् काम्बोजश्च औपमन्यवाद् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु शाम्बः शार्कराक्षः काम्बोजश्च औपमन्यवः मद्रगाराद् शौङ्गायनेः उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु मद्रगारः शौङ्गायनिः स्वातेः औष्ट्राक्षेः उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु स्वातिः औष्ट्राक्षिः सुश्रवसः वार्षगण्याद् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु सुश्रवाः वार्ष्यगण्यः प्रातरन्नाद् कौहलाद् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु प्रातरन्नः कौहलः केतोः वाज्याद् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु केतुः वाज्यः मित्रविन्दाद् कौहलाद् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु मित्रविन्दः कौहलः सुनीताद् कापटवाद् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु सुनीतः कापटवः सुते मनसः शाण्डिल्यायनात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु सुते मनाः शाण्डिल्यायनः अंशोः धानञ्जयात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु अंशुः धानञ्जयः अमावास्यात् शाण्डिल्यायनात् राधाश्च गौतमात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु राधः गौतमः गातुः गौतमात् पितुरुपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु गाता गौतमः संवर्गजितः लामकायनात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु संवर्गजित् लामकायनः शाकदासात् भाडितायनात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु शाकदंसः भाडितायनः विचक्षणात् ताण्ड्यात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु विचक्षणः ताण्ड्यः गर्दभीमुखात् शाण्डिल्यायनात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु गर्दभीमुखः शाण्डिल्यायनात् उदरशाण्डिल्याद् पितुः उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु उदरशाण्डिल्यः अतिधन्वनश्च शौनकात् मशकाश्च गार्ग्यात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु मशकः गार्ग्यः स्थिरकात् गार्ग्यात् पितुरुपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु
स्थिरकः गार्ग्यः वासिष्ठाद् चैकितानेयात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु वासिष्ठः चैकितानेयः वासिष्ठाद् आरैहण्याद् राजन्याद् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु वासिष्ठः आरैहण्यः राजन्यः सुमन्त्राद् बाभ्रवाद् गौतमाद् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु सुमन्त्रः बाभ्रवः गौतमः शूषाद् वान्नेयाद् भरद्वाजाद् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु शूषः वान्नेयः भारद्वाजः अरालात् दार्तेयाद् शौनकात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु अरालः दार्तेयः शौनकः धृतेः ऐन्द्रोदाद् शौनकाद् पितुरुपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु धृतिः इन्द्रोतः शौनकः इन्द्रोताद् शौनकाद् पितुरेव उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु इन्द्रोतः शौनकः वृषशुष्णात् वातापतात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु वृषशुष्णः वातावतः निकोथकात् भायजात्याद् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु निकोथकः भायजात्य प्रथितेः देवतरथात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु प्रतिथिः देवतरथः देवतरसः शावसायनात् पितुरुपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु देवतराः शावसायनः शवसः पितुरेव उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु शवाः अग्निभुवः काश्यपात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु अग्निभूः काश्यपः इन्द्रभुवः काश्यपात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु इन्द्रभूः काश्यपः मित्रभुवः काश्यपात् उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु मित्रभूः काश्यपः विबण्डकात् काश्यपात् पितुरुपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु विभण्डकः काश्यपः ऋष्यशृङ्गात् काश्यपात् पितुरुपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु ऋष्यशृङ्गः काश्यपः कश्यपात् पितुरेव उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु कश्यपः अग्नेः उपजायतः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तृप्तिरस्तु इनि देवतर्पणम् उपवीतमा पूणले पोट्टुंडु अदावदु वलमा पोट्टुंडु देवालोड इले एडुत्तु ओरु प्रावश्यमा किഴക്കേ पार्त्तु तर्पणम् अग्निः इन्द्राद् उपजायतः तस्मै नमस्तृप्तिरस्तु इन्द्रः वायोः उपजायतः तस्मै नमस्तृप्तिरस्तु
वायुः मृत्योः उपजायतः तस्मै नमस्तृप्तिरस्तु मृत्युः प्रजापतेः उपजायतः तस्मै नमस्तृप्तिरस्तु प्रजापतिः ब्रह्मणः उपजायतः तस्मै नमस्तृप्तिरस्तु ब्रह्मा स्वयंभूः तस्मै नमस्तृप्तिरस्तु तेभ्यो नमः आचार्येभ्यो नमस्कृत्वा अथ वंशस्य कीर्तयेत् स्वधा पूर्वेषां भवति नेतायुः दीर्घमश्नुते इत्युक्त्वा अनुक्रामेत् वंशम् आब्रह्मणः नयन्